मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ। प्रधानमंत्री नरेंद्र मोदी उत्तर प्रदेशस्य हरदोई मण्डले 94,500 किलोमीटर सुदीर्घस्य गंगा द्रुतमार्गस्य उद्घाटनम् अकरोत्। जनसमूहं सम्बोधयन् प्रधानमन्त्री श्रीमोदी अवदत् यत् गंगा यथा सहस्रवर्षाणि यावत् उत्तरप्रदेशस्य जीवनरेखा अस्ति, तथैव एषः द्रुतमार्गोऽपि अस्य राज्यस्य विकासस्य नूतन जीवनरेखा भविष्यति। श्रीमोदी अवदत् यत् आधारभूत संरचनाः जेत देशस्य द्रुततरां प्रगतिं महत्वाकांक्षां च प्रतिबिम्बयन्ति। सः अवदत् यत् गंगा द्रुतमार्गः उत्तरप्रदेशस्य एकं क्षेत्रम् अन्येन क्षेत्रेण सह संयोजयति, येन क्षेत्रीय सम्पर्कः महत्वपूर्णरूपेण संवर्धितः भवति। सः अग्रे अवदत् यत् एषा परियोजना राष्ट्रीय राजधानी क्षेत्रस्य विशालान् अवसरान् परियोजनानां च राज्यस्य विभिन्नेषु भागेषु आनेष्यति। नारीशक्ति वंदन अधिनियमस्य विरुद्धे समाजवादी दलस्य प्रधानमन्त्रिणा निन्दा कृता। अस्मिन् अवसरे मुख्यमंत्री योगी आदित्यनाथः अवदत् यत् प्रधानमन्त्रिणः दूरदृष्टेः अन्तर्गतं राज्ये उन्नत संरचनायाः विकासः अभवत्। सः अवदत् यत् विगतेषु 9 वर्षेषु राज्ये 4 लाख किलोमीटर मार्ग निर्माणस्य विकासः अभवत्। उत्तर प्रदेशस्य एक्सप्रेस वे औद्योगिक विकास प्राधिकरणेन विकसित द्रुतमार्गः राज्यस्य पश्चिम मध्य पूर्व प्रदेशान् एकेन द्रुतमार्गेण योजयिष्यति। राज्यस्य दीर्घतमः द्रुतमार्गः मेरठ प्रयागराजयोः मध्ये यात्राकालं प्रायः 12 होरात् प्रायः 6 होरापर्यन्तं न्यूनीकर्तुं शक्नोति। प्रधानमंत्री उत्तर प्रदेशस्य द्विदिवसीय यात्रायाः द्वितीय दिने प्रातःकाले श्री काशी विश्वनाथ मन्दिरं प्राप्य गर्भगृहे विधिवत् दर्शनं कृत्वा प्रार्थनाम् अकरोत्। मन्दिरात् बहिः आगमन समये भारतीय जनता पार्टी दलस्य नेतारः तस्मै डमरू त्रिशूलयोः उपहारं समर्पितवन्तः। ततः प्रधानमन्त्री मन्दिर परिसरे स्थापितां विक्रमादित्य वैदिक घटिकाम् अपि अवलोकितवान्। अत्रैव सः उपस्थितैः कतिपयैः भक्तजनैः सह संवादं कृतवान्। सर्वकारेण ऊनविंशतिशततमस्य केन्द्रीय मोटरयान नियमस्य प्रस्तावित संशोधनानि निरूपयन् प्रारूपसूचना प्रकटिता अस्ति। सद्यैव प्रसारित अस्याः अधिसूचनायाः अनुसारं सर्वकारेण उच्च इथेनॉल तथा जैव ईंधन सम्मिश्रण लक्ष्याणाम् अनुरूपम् उत्सर्जनं प्रकार अनुमोदनस्य च मानदण्डस्य अन्तर्गतं तान्त्रिक ईंधन वर्गीकरणे अद्यतनानां प्रारूपस्य प्रस्तावः प्रस्तावितः अस्ति। प्रारूपः अनेकानि प्रमुखानि परिवर्तितानि निरूपयति। हाइड्रोजन ईंधन वाहनानां वर्गीकरणं हाइड्रोजन प्लस CN इत्यतः हाइड्रोजन प्लस CNG इत्यनेन संशोधितम्। E20 ईंधनेन सह संरेखित रूपेण विशिष्ट वर्गे स्थूल वाहन भारस्य सीमा 3,000 किलोग्राम तः 3,500 किलोग्राम पर्यन्तं वर्धितम् अस्ति। पश्चिम बंगाल राज्ये विधानसभा निर्वाचनस्य द्वितीय अन्तिमचरणाय मतदानं समाप्तम्। अस्मिन् चरणे 7 मण्डलेषु आहत्य 240,100 आसनानां कृते मतदानम् अभवत्। अन्तिमसूचना प्राप्तिं यावत् प्रायः 90% यावत् मतदानम् अभिलिखितम्। ह्यः सायंकाले 6 वादनपर्यन्तं मतदानम् अनुवर्तत। सर्वकारेण ह्यः आश्वसितं यत् पश्चिम एशियायाः स्थितौ देशीय LPG आपूर्तिः सम्पूर्णे देशे कस्यापि बाधया विनैव सुगमतया प्रचलति। नवदिल्ल्याम् अन्तर्मन्त्रालयीयं वार्तालापं सम्बोधयन्ती पेट्रोलियम प्राकृतिक गैस मन्त्रालयस्य सचिवः सुजाता शर्मा इत्येषा अवदत् यत् देशे LPG वितरकानां कृते कुत्रापि शुष्कतायाः सूचना नास्ति। सा अग्रे अवदत् यत्
ऑनलाइन एलपीजी आरक्षणं तथा वितरण प्रमाणन कोड आधारितानि देशीय एलपीजी आपूर्तयः अपि सर्वकालिकम् उच्चस्तरे एव सन्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः उक्तवान् यत् भारतीय कूटनीतिः राष्ट्रियहितं संवर्धनाय अस्थिर अशान्त वैश्विक परिस्थितौ च राष्ट्रियलक्ष्याणां सिद्धये पूर्णतया सज्जः अस्ति। सः नवदिल्ल्याम् एकादश योजनायाः प्रमुखसम्मेलने भारतीय उच्च आयुक्तान् राजदूतान् विदेशमन्त्रालयस्य वरिष्ठ अधिकारिणाश्च सम्बोधितवान्। जम्मूकश्मीरस्य उपराज्यपालः मनोज सिन्हा जम्मूनगरस्य लोकभवने उच्चस्तरीय सुरक्षा समीक्षा सभायाः अध्यक्षतां कृतवान्। अस्यां सभायां विद्यमान सुरक्षा स्थितेः मूल्यांकनम् अभवत् तथा च आगामी अमरनाथ यात्रा सज्जतायाः समीक्षा जाता। अस्मिन् अवसरे वरिष्ठाः आरक्षि प्रशासनिक अधिकारिणः आरक्षि महानिर्देशकः नलिन प्रभातः च सह उपस्थिताः आसन् इति वार्ताः। धन्यवादाः।